श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्राद्यात् पारिषद्यः परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्वा न वा शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यश्च यजमानस्यमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्रच्चैर्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पितः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रदानस्य जगन्नाथस्य भूपते विष्णोर्नाम्नः सहस्रं वे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तां नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजं देवकीनन्दनस्रष्टेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकं शाङ्गधन्वागदाधर इति अस्त्रं रथाङ्गपाणिरक्षभ्य इति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः। ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसित्सैकते मौक्तिकानां। मालाक्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः। शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः। आनन्दीनाः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे। कर्णावाशशिरौद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्तं यस्य विश्वं सुरनरखगको भोगिगन्धर्वदैत्यैः। चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं। लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौस्तेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं। पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूभृते। अनेकरूपरूपाय विष्णवे प्रभविष्णवे। शशङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं। सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि। आसीनमम्बुदश्याममायताक्षमलङ्कृतं। चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं। रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयम्भुः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो दाता विधाता दातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरः प्रभुः। विश्वकर्मा मनुस्तष्टस्तविष्टस्तविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रत्यर्दनः। प्रभुतस्त्रिककुब्धामा पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्मा विश्वरेतः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिश्रितः। वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिस्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्धंश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः सुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिरुद्धेश वपुः श्रीमान् नमेयात्मा महाधृदिक्। महिष्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृतः सर्वदिक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्ता विश्रुतात्मा सुरारिः गुरो गुरुतमो धाम सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरणिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टश्शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः औषधं जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरदुर्यो वरुदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तावरस्तानुः शौरिजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्द्रक्षः पद्मगर्भः शरीरभृत् महर्द्धिर्हृद्दो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीगर्भस्परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्दिः परमस्पष्टस्तुष्टः पुष्टसुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामसमीहनः यज्ञयुज्यो महीजैश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमिः सत्त्वस्तः सिंहो भूता महेश्वरः। आदिदेवो महादेवे देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभृतभुग्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपुः सोमः पुरुजित्पुरुसत्तमः। विनयो जयः सत्यसन्धो दाशार्हः शाश्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्बोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपथस्त्रिसदाध्यक्षो महाशृङ्गः कृताकृत। महावराहो गोविन्दः सुसेनः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेदस्वङ्गोजितः कृष्णो धृद्धः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधान्वा खण्डपरशुर्दरुणो द्रविणप्रदः। दिविसस्पृक् सर्वदिग्व्यासो वाचस्पतिरयोनिजः। त्रिसामा सामगः सामा निर्वाणं भेषजं भिषक्। सन्न्यासकृच्चमशन्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्ष श्रीवास श्रीपतिः श्रीमतां वरः। श्रीधः श्रीश श्रीनिवास श्रीनिधिः श्रीविभावनः। श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः। स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विजेयात्मा सत्कीर्तिश्छिन्नसंशयः। उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतितरः प्रद्युम्नो मितविक्रमः। कालनेमी निहावीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिरुद्धेशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मणो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहवि। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वः सुनिलयो नलः। दर्पः दर्पदो दृप्तो धूर्तरोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तशतमूर्तिश्शताननः। एको नैकः सवः कः किं यतत्पदमनुत्तमम्। लोकबन्धुर्लोकनादो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदी। वीरः विषमः शून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशास्त्रामृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजशनशृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रदोधुम्बरो स्वस्थश्चाणूरान्ध्रनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः। अनुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान्। अधृतस्वधृतश्वासः प्राग्वंशो वंशवर्धनः। भारबृहत्कहितो योगी योगीशः सर्वकामदः। आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो धन्दो धमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सात्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्होऽर्हः प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुक्विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकदोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनत्सनतनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रौ कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः। विद्वतामो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः। वीरः राक्षणः सन्तो जीवनः पर्यवष्टितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुराशो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो दाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सप्तताचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयं प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रतिपामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्या मन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री षाञ्जधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। श्रीसर्वप्रहरणायुध ॐ नमः इति। वनमाली गदी शाङ्की शङ्की चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदी शाङ्की शङ्की चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदी शाङ्की शङ्की चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्यानामशेषेण प्रकीर्तितं। य इदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेः च मानवः। वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत्। वैश्योधनसमृद्धस्य शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी छात्रमाप्नुयात्। कामानावाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। भक्तिमान्य सदोत्थाय शुचित्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। अचलं श्रेयवाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति। भवत्यरोगो द्युतिमान् बला रूपा गुणान्वितः। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गान् यतितरत्याशु पुरुषः पुरुषोत्तमं। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानामाशुभं विद्यते क्वचित्। जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः। युज्येतात्मा सुखशान्तिश्रीदिति स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौश्च चन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं। जगद्वशे वर्त्यतेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकन्यहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमनमाचारः प्रथमं परिकल्पते। आचार्यप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि दातवः। जङ्गमां जङ्गमां चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तदा साङ्ख्यं विद्यशिल्पादिकर्म च। वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूताननेकशः। त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं। पठ्यते इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवम्। ॐ नम इति। अर्जुन उवाच। पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम। भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मम नाम सहस्रेण स्तोतुमिच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। स्तुत एव न संशय। ॐ नम इति। व्यास उवाच। वासनाद्वासुदेवस्य वासितं भुवनत्रयम्। सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते। ॐ नम इति। पार्वत्युवाच। केनोपायेन लघुना विष्णोर्नाम सहस्रकं। पठ्यते पण्डितैर्नित्यं स्तोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नम इति। ब्रह्म उवाच। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिण। ॐ नम इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच। अनन्यश्चिन्तयन्तो मां ये जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णा शिथिलास्तभीता घोरेषु च व्याधिषु वर्तमानः सङ्कीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। इति श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। इति श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम्।